ஸ்ரீமன் நாராயணியம் தசக்கம் இருவது யோகீஸ்வர சரித்தம் ரிஷப ரிஷபோகீஸ்வரரி வரலாறு ஸ்ரீஹரையே நமக கோபிகா ஜீவனஸ்மரணம் கோவிந்தா प्रियव्रतस्य प्रियपुत्रभूताद् आग्नेद्रराजादुदितोहि नाभिः त्वां दृष्ट्वा निष्ठदमिष्टिमध्ये तवैव तुष्ट्यैकृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्त्यमाणः स्वयं जनिष्ये ब्रुवाणः तिरोददा बर्खिषि विश्वमूर्ते नाभिप्रियाया मत मेरुदेव्यां त्वमंशतो भूर्षभाभिधानक अलोक सामान्यगुणप्रभाव प्रभाविताशेष त्वयि त्रिलोकी निधाय मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्ष कृतादमर्षाद्वर्ष नास्मिन्न यदा तदा निजयोगशक्त्या स्ववर्ष व्यददा कमणीं जयन्तीम् अतोद्वह न्नात्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवन् योगिवराणवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तवशेषपुत्रापो बलाद्भूसुरभूय मेयुः उक्त्वा सुतेभ्योतमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयम् गतः पारमहंस्य वृत्तिम् अदा जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशम् कुर्वन् भवान् सर्वनिरस्य विकारहीनो विचचार कृत्स्ना महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्यपरं स्वरूपं गवा कृताङ्गकुटकाचले त्वं गापान् ममापा श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द